नमः अष्टमङ्गलविशेषवदानिनाथाय नमः। ओम निरीमनमसोविशेषवदानिनाथाय नमः। ओम निरीमनं सिंहासन विशेषवदानिनाथाय नमः। ओम निरीमनं भामण्डल विशेषवदानिनाथाय नमः। ओम निरीमनं छत्रत्ते विशेषवदानिनाथाय नमः। ओम निरीमनं चतुष्षष्टि चक्र विशेषवदानिनाथाय नमः। ओम निरीमनं पुष्पष्टि विशेषवदानिनाथाय नमः। ओम निरीमनं दुन्दि विशेषवदानिनाथाय नमः। ओम निरीमनं दिव्य विशेषवदानिनाथाय नमः। ओम निरीमनं अनंतज्ञान विशेषवदानिनाथाय नमः। ओम निरीमनं अनंत दर्शन विशेषवदानिनाथाय नमः। ओम निरीमनं अनंत सुख विशेषवदानिनाथाय नमः। ओम निरीमनं अनंत बल विशेषवदानिनाथाय नमः। ओम निरीमनं भौतिकादिनाथाय नमः। ओम निरीमनं अनप्रयान्तियोदानिनाथाय नमः। ओम निरीमनं केवलज्ञान्तियोदानिनाथाय नमः। ओम निरीमनं बीजभूतिरितियोदानिनाथाय नमः। ओम निरीमनं कोष्ठज्ञानतियोदानिनाथाय नमः। ओम निरीमनं पाषाणितियोदानिनाथाय नमः। ओम निरीमनं सम्यक्तियोदानिनाथाय नमः। ओम निरीमनं दुरसायतियोदानिनाथाय नमः। ओम निरीमनं दुर्सिद्धियोदानिनाथाय नमः। ओम निरीमनं दुर्हान्तियोदानिनाथाय नमः। ओम निरीमनं दूषणतियोदानिनाथाय नमः। ओम निरीमनं दुर्सिद्धियोदानिनाथाय नमः। ओम निरीमनं तस्विद्धियोदानिनाथाय नमः। ओम निरीमनं चतुर्दशविद्धियोदानिनाथाय नमः। ओम निरीमनं अष्टामान्तियोदानिनाथाय नमः। ओम निरीमनं प्रज्ञासमन्तियोदानिनाथाय नमः। ओम निरीमनं प्रतिवृत्तियोदानिनाथाय नमः। ओम निरीमनं पादविग्रहतियोदानिनाथाय नमः। ओम निरीमनं मणिमा विग्रहतियोदानिनाथाय नमः। ओम निरीमनं महिमा विग्रहतियोदानिनाथाय नमः। ओम निरीमनं लघिमा विग्रहतियोदानिनाथाय नमः। ओम निरीमनं गरिमा विग्रहतियोदानिनाथाय नमः। ओम निरीमनं प्राप्ति विग्रहतियोदानिनाथाय नमः। ओम निरीमनं प्राका विग्रहतियोदानिनाथाय नमः। ह्रीं श्रीं क्लीं ऐं मणं बं मं मं शं तं पं बं मं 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 हं मं शं शं तं तं पं पं झं झं गिं गिं छिं छिं दां दां द्रीं द्रीं द्रविद्रविणमूर्ति भगवते श्रीमते ओम ह्रीं क्रों ओं पं खंडे खंडे जय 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 पच पच पाचे पाचे ओम नमो नम झं गिं छिं मं झं झं रयसा छां छिं छुं छे छे छौ छं चा छिं नां द्रीं नुं ह्रीं ह्रैं रौं रं रा दां द्रीं द्रविद्रविणमूर्ति भगवते श्रीमते ठाठाशाकं शिरस्सु वृद्धिरस्सु तुष्यस्सु पुष्यस्सु शान्तिरस्सु कान्तिरस्सु कल्याणमस्तु। एवमस्माकं काश्यदातं शबरिमानर्थं श्रीमदाय सर्वपरमेश्वरतायै नमो नमः। अस्माकं शान्तिभट्टार पादपभिषादं सद्धर्म शिवलय आरोग्यस्य वृद्धिरस्तु सद्धर्म शोषिषु पश्येषु। ओम बृहस्पति चतुर्विंशति अनंतो भगवन्ता सर्वज्ञ परमंगलां देशमाकं यमुक्त सिद्धिं तन्वन्तु सद्धर्म कार्येषु यामुक्त सिद्धिं प्रयच्छ। ओम नमो भगवते श्रीमते श्रीमद्भाषितंगाय श्रीमदत्त रूपाय दिव्यतेजोमूर्ते ब्राह्मण्य मंडिताय द्वारगण सहिता अंश सहिता शिक्षण केवल ज्ञान लक्ष्मी शोभिताय अष्टादशताय सचताशी गुण सहिताय परमेश्वरिताय ईश्वरमय ज्ञानाय स्वयं सिद्धाय बुद्धाय परमात्मने परम सुखाय त्रिलोकमेता अनंत संसार चक्र प्रवर्तनाय अनंत ज्ञान दसम बीज सुखास्पदाय त्रिलोक महेश्वराय शक्ति ज्ञानाय शक्ति ब्राह्मणे प्रथमणा मंडल मंडिताय ऋषियायका शाविका नमोचर्तमोक्षविनाशनाय घातिकाम चेंकाय जय पयेष्मकम क्षमा शांति करने वाले कराने वाले देखने वाले सुनने वाले ध्यान। अभिषेक पूजन प्रसाद अस्माकं शिवकानां सर्व दोष रोग शोक भय पीड़ा नाशं भवतु। ओम नमो भगवते पचिया से दुष्कर्मशाय दिव्य तेजोमूर्ते नमः। शांतिनाथाय शांतिकराय शर्मिक प्रनाशाय शत्रुका मृत्यु विनाशाय शप्रक छुदोपद्र विनाशाय शबरे शांतिकराय ओम राम भीम नमः। मम सर्वे शांति गुरु गुरु। सर्वतुष्टिं कुरु कुरु मम सर्वतुष्टिं कुरु कुरु मम कामं नदी कामं बलि कामं कृतं पापं वैरं च अग्निवायुभयं सर्वशत्रुविघ्नं सर्वोपसर्गं सर्वविघ्नं सर्वराजमयं सर्वचोरदुष्भयं सर्वसर्पदृष्टिसिंहादिभयं सर्वग्रहभयं सर्वदोषं व्याधिं डाम्नं च सर्वमन्त्रं सर्वात्मघातं परघातं च सर्वशूलरोगं कुक्षिरोगं अक्षिरोगं स्वरोगं जररोगं च शमनमारे सर्वगजाघोष महिषाज मारे सर्वशस्यधान्य वृक्षलता गुल्म पत्र पुष्प फल मारे सर्वराष्ट्र मारे सर्वक्रूर बेताल शाक्नी डाकनी भयानी सर्ववेदनीय सर्वमोहनीय सर्वापशमारे अस्माकं शास्त्री श्री श्री फुलचकी डॉक्टर अरुण कुमार जी, अनिल कुमार जी, अजय कुमार जी, अलंकार जी, प्रकार जी, संगीत जी, श्रीमती ममता कुमार श्रीमान बीना निवासा शास्त्री श्री श्री नंदन लाल जी, अजय कुमार जी, अरविंद कुमार जी, सुनील जी, संतोष जी, प्रियांश प्रणव, सौम्य खुशी, श्रीमती अनिता जैन, बड़े बाबा के मंदिर का शीघ्र शीघ्र प्रारंभ हो। इसी मंगल कामना से अशुभ करने दुखानी, अशुभ करने दुखानी, अशुभ करने दुखानी, दुष्जन के दान मंत्र तंत्र दृष्टि मुष्टि छच्छित दोषान सब दुष्ट दीप दान पीर नन शिवनी दोषान सर्वास के लिए ज्ञान जो दुश्मनानी सब स्थावर जंगम वैश्विक सर्वाधिक दोषान सब शिना सब पदाधिक दोषान पर तुम्हारे चक्र विद्वेषम मन बचकनाधिक दोषान ओम निवास चक्रविदम सत्य बले शौर्य वीर शांति सर्व जीवानंदम जनानंदम भव्यानंदम गोकुलानंदम च शर्वराजानंदम शर्वनामनगर खेतकर मतम पत्तम नमो संभानंदम शर्वानंदनम कुरु कुरु यशकं लोकेषु व्याधिविषं वजितं अभ्यमिच्छं आरोग्यं स्वस्तिरस्तु विजयते शान्तिरस्तु सिद्धमस्तु जयोस्तु नित्यमारोग्यमस्तु। अस्माकं आचर्य स्वापित एवं शुभदति चित्कर्णिमा शीघ्र शीघ्र पूर्ण एवं समस्त मुख पशुओं की रक्षा के तो शिवमंगल से तुष्टिरस्तु पुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु शुभमस्तु अभिवृद्धिरस्तु दीर्घायुरस्तु कुलगोत्र शंतु शधर्म शिवलय वृद्धिरस्तु। ओम ह्रीं श्रीं क्लीं मे मनः शोषण मोक्ष शांति कुरु कुरु। ओम ह्रीं श्रीं क्लीं मे मनः शोषण मोक्ष शांति कुरु कुरु। ओम ह्रीं श्रीं क्लीं मे मनः शोषण मोक्ष शांति कुरु कुरु। ओम ह्रीं श्रीं क्लीं मे मनः शोषण मोक्ष शांति कुरु कुरु। ओम ह्रीं श्रीं क्लीं मे मनः शोषण मोक्ष शांति कुरु कुरु। ओम ह्रीं श्रीं क्लीं मे मनः शोषण मोक्ष शांति कुरु कुरु। ओम ह्रीं श्रीं क्लीं मे मनः शोषण मोक्ष शांति कुरु कुरु। ओम ह्रीं श्रीं क्लीं मे मनः शोषण मोक्ष शांति कुरु कुरु। ओम ह्रीं श्रीं क्लीं मे मनः अश्यौषण मोक्ष शांति कुरु कुरु। आयुर्वल्लिविलासं सकल सुफलिदायिका सनल्पं धीरं वीरं शरीरं निर्मोहनायकनतं च कीर्तिं सिद्धिं वृद्धिं समृद्धिं प्रतिदणे स्फुरति प्रतापं कान्तिं शान्तिं क्षमान्तिं विद्यति जगन्माता शान्ति शान्ति द्वारा शान्ति द्वारा संपूजिकानां प्रतिपालिकानां सामनितबोधनानां देशस्य राष्ट्रस्य पुरस्य राज्ञं करोतु शान्ति भगवान् जिनेन्द्र करोतु शान्ति भगवान् जिनेन्द्र करोतु शान्ति भगवान् जिनेन्द्र। कुल शांतिनाथ भगवान की जय।